अथ पञ्चषष्टितमः सर्गः। अथ रात्र्याम् व्यतीतायाम् प्रातरेवापरेहनि वन्दिनः पर्युपातिष्ठंस्तत्पार्थिवनिवेशनम् सूताः परमसंस्कारामागधाश्चोत्तमश्रुताः गायकाः श्रुतिशीलाश्च निगदन्तः पृथक् पृथक् राजानम् स्तुवताम् तेषामुदात्ताभिहिताशिषाम् प्रासादाभोगविस्तीर्णस्तुतिशब्दो ह्यवर्तत ततस्तु स्तुवताम् तेषाम् सूतानाम् पाणिवादकाः अपदानान्युदाहृत्य पाणिवादान्यवादयन् तेन शब्देन विहगाः प्रतिबुद्धाश्च सस्वनुः शाखास्थाः पञ्जरस्थाश्च ये राजकुलगोचराः याहृताः पुण्यशब्दाश्च वीणानाम् चापि निस्वनाः आशीर्गेयम् च गाथानाम् पूरयामास वेश्मतत् ततः शुचसमाचाराः पर्युपस्थानकोविदाः स्त्रीवर्षवरभूयिष्ठा उपतस्थुर्यथा पुरा हरिचन्दनसम्पृक्तमुदकम् काञ्चनैर्घटैः आनिन्यस्नानशिक्षाज्ञा यथा कालम् यथाविधि मङ्गलालम्भनीयानि प्राशनीयान्युपस्करान् उपानिन्यस्तथा पुण्याः कुमारी बहुला स्त्रियः सर्वलक्षणसम्पन्नम् सर्वम् विधिवदर्चितम् सर्वम् सुगुणलक्ष्मीवत्तदभूदाभिहारिकम् ततः सूर्योदयम् यावत् सर्वम् परिसमुत्सुकम् तस्थावनुपसम्प्राप्तम् किम् स्विदित्युपशङ्कितम् अथ याः कोसलेन्द्रस्य शयनम् प्रत्यनन्तराः ता स्त्रियस्तु समागम्य भर्तारम् प्रत्यबोधयन् अथाप्युचितवृत्तास्ता विनयेन नयेन च न ह्यस्य शयनम् स्पृष्ट्वा किञ्चिदप्युपलेभिरे ता स्त्रियः स्वप्नशीलज्ञाश्चेष्टाम् सञ्चलनादिषु तावे पथुपरीताश्च राज्ञः प्राणेषु शङ्किताः प्रतिस्रोतस्तृणाग्राणाम् सदृशम् सञ्चकाशिरे अथ सन्देहमानानाम् स्त्रीणाम् दृष्ट्वा च पार्थिवम् यत्तदाशङ्कितम् पापम् तदा जज्ञे विनिश्चयः कौसल्या च सुमित्रा च पुत्रशोकपराजिते प्रसुप्तेन प्रबुध्येते यथा कालसमन्विते निष्प्रभासा विवर्णा च सन्ना शोकेन सन्नता नव्यराजत कौसल्या तारेवतिमिरावृता कौसल्यानन्तरम् राज्ञः सुमित्रा तदनन्तरम् न स्म विभ्राजते देवी शोकाश्रुलुलितानना ते च दृष्ट्वा तदा सुप्ते उभे देव्यौ च तम् नृपम् सुप्तमेवोद्गतप्राणमन्तः पुरममन्यत ततः प्रचुक्रुशुर्दीनाः सस्वरन्तावराङ्गनाः करेणेव इवारण्ये स्थानप्रच्युतयूथपाः तासामाक्रन्दशब्देन सहसोद्गतचेतने कौसल्या च सुमित्रा च त्यक्तनिद्रे बभूवतुः कौसल्या च सुमित्रा च दृष्ट्वा स्पृष्ट्वा च पार्थिवम् हा नाथेति परिकृष्य पेततुर्धरणीतले सा कोसलेन्द्रदुहिता चेष्टमाना महीतले न भ्राजते रजोध्वस्ता तारेव गगनच्युता नृपेशान्तगुणे जाते कौसल्याम् पतिताम् भुवि अपश्यंस्ता स्त्रियः सर्वा हताम् नागवधूमिव ततः सर्वा नरेन्द्रस्य कैकेयी प्रमुखा स्त्रियः रुदत्यः शोकसन्तप्ता निपेतुर्गतचेतनाः ताभिः सबलवान्नादः क्रोशन्तीभिरनुद्रुतः येन स्फीतीकृतो भूयस्तद्गृहम् समनादयत् तत्परित्रस्तसम्भ्रान्तपर्युत्सुकजनाकुलम् सर्वतस्तु मूलाक्रन्दम् परितापार्तबान्धवम् सद्यो निपतितानन्दम् दीनम् विक्लवदर्शनम् बभूव नरदेवस्य सद्मदिष्टान्तमीयुषः अतीतमाज्ञायतु पार्थिवर्षभम् यशस्विनम् तम् परिवार्य पत्न्यः वृषम् रुदत्यः करुणम् सुदुःखिताः प्रगृह्य बाहूव्यलपन्ननाथवत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 65तमः सर्गः।